तपः स्वाध्याय ईश्वर प्रणिधानानि क्रियायोगः तपः स्वाध्याय ईश्वर प्रणिधानानि क्रियायोगः समाधि भावनार्थः क्लेश तनूकरणार्थश्च समाधि भावनार्थः क्लेश तनूकरणार्थश्च अविद्या अस्मिता राग द्वेष अभिनिवेशाः क्लेशाः अविद्या अस्मिता राग द्वेष अभिनिवेशाः क्लेशाः अविद्या क्षेत्रमुत्तरेषां प्रसुप्त तनु विच्छिन्न उदाराणां अविद्या क्षेत्रमुत्तरेषां प्रसुप्त तनु विच्छिन्न उदाराणां अनित्य अशुचि दुःख अनात्मसु नित्य शुचि सुख आत्मख्यातिः अविद्या अनित्य अशुचि दुःख अनात्मसु नित्य शुचि सुख आत्मख्यातिः अविद्या तृक् दर्शन शक्त्योः एकात्मता इव अस्मिता तृक् दर्शन शक्त्योः एकात्मता इव अस्मिता सुखानुशयी रागः सुखानुशयी रागः दुःखानुशयी द्वेषः दुःखानुशयी द्वेषः स्वरसवाही विदुषोऽपि समारूढः अभिनिवेशः स्वरसवाही विदुषोऽपि समारूढः अभिनिवेशः ते प्रतिप्रसवहेयाः सूक्ष्माः ते प्रतिप्रसवहेयाः सूक्ष्माः ध्यानहेयाः तद्वृत्तयः ध्यानहेयाः तद्वृत्तयः क्लेशमूलः कर्माशयो दृष्टादृष्टजन्मवेदनीयः क्लेशमूलः कर्माशयो दृष्टादृष्टजन्मवेदनीयः सति मूले तद्विपाको जात्यायुर्भोगाः सति मूले तद्विपाको जात्यायुर्भोगाः ते ह्लाद परितापफलाः पुण्यापुण्यहेतुत्वात् ते ह्लाद परितापफलाः पुण्यापुण्यहेतुत्वात् परिणाम ताप संस्कार दुःखैः गुणवृत्ति विरोधाच्च दुःखमेव सर्वं विवेकिनः परिणाम ताप संस्कार दुःखैः गुणवृत्ति विरोधाच्च दुःखमेव सर्वं विवेकिनः हेयं दुःखमनागतम् हेयं दुःखमनागतम्
द्रष्ट्र दृश्ययोः संयोगो हेय हेतुः द्रष्ट्र दृश्ययोः संयोगो हेय हेतुः प्रकाश क्रिया स्थितिशीलं भूतेन्द्रियात्मकं भोगापवर्गार्थं दृश्यम् प्रकाश क्रिया स्थितिशीलं भूतेन्द्रियात्मकं भोगापवर्गार्थं दृश्यम् विशेष अविशेष लिंगमात्र अलिंगानि गुणपर्वाणि विशेष अविशेष लिंगमात्र अलिंगानि गुणपर्वाणि द्रष्टा दृशिमात्रः शुद्धोपि प्रत्ययानुपश्यः द्रष्टा दृशिमात्रः शुद्धोपि प्रत्ययानुपश्यः तदर्थ एव दृश्यस्य आत्मा तदर्थ एव दृश्यस्य आत्मा कृतार्थं प्रतिनष्टं अपि अनष्टं तत् अन्यसाधारणत्वात् कृतार्थं प्रतिनष्टं अपि अनष्टं तत् अन्यसाधारणत्वात् स्वस्वामिशक्त्योः स्वरूप उपलब्धिहेतुः संयोगः स्वस्वामिशक्त्योः स्वरूप उपलब्धिहेतुः संयोगः तस्य हेतुः अविद्या तस्य हेतुः अविद्या तदभावात् संयोगाभावो हानं तद्दृशे कैवल्यम् तदभावात् संयोगाभावो हानं तद्दृशे कैवल्यम् विवेकख्यातिः अविप्लवा हानोपायः विवेकख्यातिः अविप्लवा हानोपायः तस्य सप्तधा प्रान्तभूमिः प्रज्ञा तस्य सप्तधा प्रान्तभूमिः प्रज्ञा योगाङ्गानुष्ठानात् अशुद्धिक्षये ज्ञानदीप्तिः आविवेकख्यातेः योगाङ्गानुष्ठानात् अशुद्धिक्षये ज्ञानदीप्तिः आविवेकख्यातेः यम नियम आसन प्राणायाम प्रत्याहार धारणा ध्यान समाधयः अष्टौ अंगानि यम नियम आसन प्राणायाम प्रत्याहार धारणा ध्यान समाधयः अष्टौ अंगानि अहिंसा सत्य अस्तेय ब्रह्मचर्य अपरिग्रहाः यमाः अहिंसा सत्य अस्तेय ब्रह्मचर्य अपरिग्रहाः यमाः जाति देश काल समय अनवच्छिन्नाः सार्वभौमा महाव्रतम् जाति देश काल समय
अनवच्छिन्नः सार्वभौमः महाव्रतम् शौच संतोष तपः स्वाध्याय ईश्वर प्रणिधानानि नियमाः शौच संतोष तपः स्वाध्याय ईश्वर प्रणिधानानि नियमाः वितर्क बोधने प्रतिपक्ष भावनम् वितर्क बोधने प्रतिपक्ष भावनम् वितर्का हिंसादयः कृतकारिता अनुमोदिताः लोभ क्रोध मोहपूर्वकाः मृदु मध्य अधिमात्राः दुःख अज्ञान अनंत फलाः इति प्रतिपक्ष भावनम् वितर्का हिंसादयः कृतकारिता अनुमोदिताः लोभ क्रोध मोहपूर्वकाः मृदु मध्य अधिमात्राः दुःख अज्ञान अनंत फलाः इति प्रतिपक्ष भावनम् अहिंसा प्रतिष्ठायां तत्सन्निधौ वैरत्यागः अहिंसा प्रतिष्ठायां तत्सन्निधौ वैरत्यागः सत्य प्रतिष्ठायां क्रियाफल आश्रयत्वम् सत्य प्रतिष्ठायां क्रियाफल आश्रयत्वम् अस्तेय प्रतिष्ठायां सर्वरत्न उपस्थानम् अस्तेय प्रतिष्ठायां सर्वरत्न उपस्थानम् ब्रह्मचर्य प्रतिष्ठायां वीर्यलाभः ब्रह्मचर्य प्रतिष्ठायां वीर्यलाभः अपरिग्रहस्थैर्ये जन्मकथन्ता संबोधः अपरिग्रहस्थैर्ये जन्मकथन्ता संबोधः शौचात् स्वांगजुगुप्सा परैरसंसर्गः शौचात् स्वांगजुगुप्सा परैरसंसर्गः सत्वशुद्धि सौमनस्य ऐकाग्र्य इन्द्रियजय आत्मदर्शन योग्यत्वानि च सत्वशुद्धि सौमनस्य ऐकाग्र्य इन्द्रियजय आत्मदर्शन योग्यत्वानि च संतोषात् अनुत्तमः सुखलाभः संतोषात् अनुत्तमः सुखलाभः काय इन्द्रिय सिद्धिः अशुद्धिक्षयात् तपसः काय इन्द्रिय सिद्धिः अशुद्धिक्षयात् तपसः स्वाध्यायात् इष्टदेवता संप्रयोगः स्वाध्यायात् इष्टदेवता संप्रयोगः समाधिसिद्धिः ईश्वरप्रणिधानात् समाधिसिद्धिः ईश्वरप्रणिधानात्
स्थिरसुखमासनम् स्थिरसुखमासनम् प्रयत्नशैथिल्य अनन्तसमापत्तिभ्याम् प्रयत्नशैथिल्य अनन्तसमापत्तिभ्याम् ततो द्वन्द्वानभिघातः ततो द्वन्द्वानभिघातः तस्मिन् सति श्वासप्रश्वासयोः गतिविच्छेदः प्राणायामः तस्मिन् सति श्वासप्रश्वासयोः गतिविच्छेदः प्राणायामः बाह्य आभ्यन्तरस्तम्भवृत्तिः देश काल संख्याभिः परिदृष्टो दीर्घसूक्ष्मः बाह्य आभ्यन्तरस्तम्भवृत्तिः देश काल संख्याभिः परिदृष्टो दीर्घसूक्ष्मः बाह्य आभ्यन्तर विषयाक्षेपी चतुर्थः बाह्य आभ्यन्तर विषयाक्षेपी चतुर्थः ततः क्षीयते प्रकाशावरणम् ततः क्षीयते प्रकाशावरणम् धारणासु च योग्यता मनसः धारणासु च योग्यता मनसः स्वविषय असंप्रयोगे चित्तस्य स्वरूपानुकार इव इन्द्रियाणां प्रत्याहारः स्वविषय असंप्रयोगे चित्तस्य स्वरूपानुकार इव इन्द्रियाणां प्रत्याहारः ततः परमावश्यता इन्द्रियाणां ततः परमावश्यता इन्द्रियाणाम् इति साधनपादः द्वितीयः